व्याख्या मुद्रां करसरसिजैः पुस्तकं शंखचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य व्याख्यानं चलति। अद्य तुजादीनां दीर्घोऽभ्यासस्य लिटि धातोरनभ्यासस्य संज्ञङो एतेषां सूत्राणां यथासमयं व्याख्यानं भवितुमर्हति। तुजादीनां दीर्घोऽभ्यासस्य इति सूत्रविषये काशिकाकारः वदति तुजादीनाम् अत्र यः आदिशब्दः वर्तते सः प्रकारे अर्थे वर्तते। तुजादीनामिति प्रकारे आदिशब्दः। प्रश्नः भवति कश्च प्रकारः, प्रकारिति शब्देन कस्य ग्रहणं? तदा काशिकाकारः समादधाति तुजेः दीर्घोऽभ्यासस्य न विहितः दृश्यते च ये तथा भूतास्ते तुजादयः। तुजेः दीर्घोऽभ्यासस्य अत्र किमस्ति? तुजादयः ये धातवः तत्र अभ्यासस्य दीर्घः कुत्रापि न विहितः वर्तते केनापि सूत्रेण, किन्तु दृश्यते प्रयोगेषु ते ये तथा भूताः सन्ति, अर्थात तत्सदृशाः तत्प्रकाराः तत्सदृशाः ते तुजादयः। किं भवति तत्र? तेषाम् अभ्यासस्य दीर्घः साधुर्भवति। यदा अत्र तू तुजानः मा महानः एवं अनड्वान् दाधार व्रतम मीमाय दाधार स तू ताव, तो अत्र किं दृश्यते? अत्र महधातोः शानच् प्रत्यय कृते स्थिति मा महानः एवं तुज धातोः शानच् प्रत्यय कृते तू तुजानः एवमेव ध्रीधारण पोषणयोः धातोः तत्र दाधारः मांग धातोः मीमाय एवमेव तू ताव। तो अत्र सर्वत्र किमस्ति? अभ्यासस्य दीर्घः वर्तते। एवं भूताः ये धातवः ते तुजादयः वक्तुं शक्यन्ते इति कथनस्य आशयः। दीर्घश्च एषां छन्दसि प्रत्यय विषये एव दृश्यते। एतदपि ज्ञातव्यमस्ति। अर्थात् अत्र तथा भूतः दीर्घः अभ्यासस्य छन्दसि प्रयोगे दृश्यते, सामान्य प्रयोगे न दृश्यते। दीर्घस्यैषां छन्दसि प्रत्यय विशेषे एव दृश्यते, ततो अन्यत्र दीर्घः न भवति।
अत्र तुतोज शबलान् हरीन् अत्र तुतोज इति भवति, तूतोज इति न भवति। एवं ईदृशम् एतस्य व्याख्यानं सूत्रस्य काशिका ग्रन्थे समायातम्। पश्यामस्तावत् भाष्यकारः एतस्मिन् विषये किं वक्ति। भाष्यकारः पूर्वं वार्तिकं प्रस्तौति तुजादिषु छन्दः प्रत्ययग्रहणम्, अर्थात तुजादीनां दीर्घोऽभ्यासस्य इति सूत्रस्य या प्रवृत्तिः स छन्दसि विषये भवति, न तु लौकिक प्रयोग विषये। तुजादीनां छन्दः प्रत्ययग्रहणं कर्तव्यं, छन्दस्तुजानां दीर्घः भवति अभ्यासस्य, सर्वत्र न भवति। अस्मिंश्चास्मिंश्च प्रत्यय इति वक्तव्यम्, अर्थात अस्मिंश्चास्मिंश्च अर्थात एतद् विषयकमेव तत्र प्रत्ययग्रहणं तादृशं करणीयं, तत्र प्रत्यय विषये अत्र दीर्घः भवति। इह महाभूत तुतोज शबलान् हरि, अर्थात लौकिक प्रयोगे न भवेत् नाम। भाष्यकारः अग्रे तत्र वार्तिकं तत्र प्रस्तूय कथयति अनारंभो वा अपरिगणत्वात्, अर्थात एतस्य सूत्रस्य आवश्यकता अपि नास्ति, एतस्य उपदेशः न करणीयः। अनारंभो वा छन्दसि दीर्घस्तु अस्य नाय्यः, अर्थात अत्र छन्दसि यः दीर्घः अत्र कथितः वर्तते सः अत्र न्यायः नास्ति। कथमिति? अपरिगणत्वात्, तुजादीनां किञ्चित् परिगणनं न कुत्रापि कृतं वर्तते। एते धातवः तुजादिगण पठिताः ते अभ्यास विषये दीर्घं लभन्ते, छन्दसि विषये एवं रूपेण तत्र किञ्चित् परिगणनं भवेन्नाम, न तद् दृश्यते तादृशं किमपि परिगणनम्। अतः नै छन्दसि दीर्घस्य परिगणनं कर्तुं शक्यं, छन्दसि दीर्घस्य परिगणनं कर्तुं न शक्यं। किं कारणं न कर्तुं शक्यम्? अन्येषां च दर्शनात् येषामपि दीर्घत्वं नारभ्यते तेषामपि छन्दसि दीर्घत्वं दृश्यते। येषां किमपि सूत्रं न दीर्घविधायकं तथापि तत्र दीर्घः दृश्यते। यथा पुरुषः शब्दः वर्तते, पुरुषः इति पूघटकस्य उकारस्य दीर्घविधायं किमपि सूत्रं नास्ति, तथापि पूरुषः इति रूपं भवति। सहस्रशीर्षः पुरुष पूरुषः एवं रूपेण पुरुषः तत्तु पुरुषः एव वर्तते। अन्यत्र तत्र तस्मिन्नेव सूक्ते अन्यस्मिन् तत्र मन्त्रे पूरुषः इत्यपि। एवं नरक विषये नारकः इति प्रयोगः भवति, अत्रापि किञ्चित् सूत्रं नास्ति तत्र दीर्घविधायकं, तथापि तत्र दीर्घः दृश्यते। उच्यते अनेकान्तत्वाच्च, येषां च अपि आरभ्यते तेषामपि अनेकान्तः, यस्मिन्नेव च प्रत्यये दीर्घत्वं दृश्यते तस्मिन्नेव च प्रत्यये न दृश्यते। एवमपि स्थितिः वर्तते। अन्यत्र यस्मिन् प्रत्यये परे दीर्घः दृश्यते तस्मिन्नेव प्रत्यये परे अन्यत्र न दृश्यते। येषामपि दीर्घत्वं नारभ्यते तेषामपि छन्दसि दीर्घत्वं दृश्यते। उभय स्थितिः वर्तते। तो येषां च अपि आरभ्यते तेषामपि अनेकान्तः। कथं? यस्मिन्नेव च प्रत्यये दीर्घत्वं दृश्यते तस्मिन्नेव च प्रत्यये न दृश्यते। उभय स्थितिः वर्तते। यथा मां महानः उक्थपात्रं ममहान एवं रूपेण अत्रापि स्थितिः दृश्यते। तो अनेन ज्ञायते यत् एतत्सूत्रस्य दीर्घविधानस्य तत्र आवश्यकता नास्ति,
छान्दसत्वात् स्वयमेव तत्र दीर्घः स्यात् किमपि यं भूतं सूत्रं नास्ति तत्र दीर्घविधानं तथा कुर्यात् यस्य सूत्रस्य यस्य प्रयोगस्य किमपि सूत्रं नास्ति दीर्घविधानं तत्रापि दीर्घः दृश्यते। एवं रीत्या एतत् सूत्रम् अनारम्भणीयम् अर्थात् अनेन एतत् सूत्रं प्रत्याख्यातं भवति। किन्तु अत्र विचारणीयमस्ति एतत् सूत्रं प्रत्याख्यातं यद्यपि भाष्यदृष्ट्या विशेषतः कात्यायनदृष्ट्या तस्य प्रत्याख्यानस्वरूपम् अत्र परिदृश्यते, तथापि सर्वत्र छन्दसि विषये परिकल्पनमेव न भवति। अतएव शास्त्रकारैः तथा भूतानि शास्त्राणि निर्मितानि सन्ति येन वैदिक प्रयोगेषु तादृशं कार्यं दृश्यते। अतः तादृशमेव अभ्यास विषये दीर्घादि दर्शनार्थं कल्पनां विनैव शास्त्र प्रयोगेण तेषां साधुत्व विधानार्थं तुजादीनां दीर्घोऽभ्यासस्य इति सूत्रं चरितार्थं भवति। अतः तस्य सर्वथा वैफल्यस्य अभावात् अत्र एतस्य सूत्रस्य आरम्भः करणीयः इति प्रतीयते। अतएव पाणिनिः एतादृशं सूत्रम् अत्र उक्तवान्। अन्यथा पाणिनिः अपि जानाति यम् एवं रीत्या एतस्य समाधानं सूत्रं विना भवितुमर्हति, सूत्रम् आवश्यकं, तथापि सूत्रम् आरब्धवान् पाणिनिः अनेन ज्ञायते एतस्य एवं तत्र प्रयोगस्य फलं भवितुमर्हति। तो इत्थम् एतत् सूत्रं व्याख्यातं भवति अत्र भाष्यदृष्ट्या। अधुना तत्र अग्रिमं सूत्रं वर्तते लिटि धातोरनभ्यासस्। एतत् सूत्रं प्रसिद्धं सूत्रं वर्तते। लिट् धातु लिटि परे अनभ्यासस्य नित्यं भवति। एतद्विषये अत्र काशिकाकारः सूत्रमिदं व्याचक्षाणः कथयति। लिटि परतः अनभ्यासस्य धातोः अवयवस्य प्रथमस्य एकाचः द्वितीयस्य वा यथा योगं द्वे भवतः पपाच पपाठ ओर्णु नाव वाच्यः ऊर्णोर्णुवद्भावः इति वचनात् तत्र तो अत्र किं भवति? लिटि परे अभ्यास धातुस्य प्रथमस्य एकाचः द्वितीयस्य वा यथा योगं द्वे भवतः यथा अत्र पपाच पपाठ पोर्णुनाव अत्र प्रथमः एकाचः द्वितीयं भवति। वाच्य ऊर्णोर्णुवत् भावः इति वचनात् ऊर्णोतेः ईजादेः ईजादिर्गुतुमतो निच्छाना इत्यत्र अत्र आम भावः न भवति। लिटि इति किम्? लिटि इति कथं कृतं वर्तते? उच्यते यत्र लुट् लकारः तत्रापि द्वित्वं न भवेत् इति कृत्वा अत्र लिट् ग्रहणं कृतम्। तेन तत्र क्री धातुः कर्ता इति रूपं, ह्री धातुः हर्ता इति रूपं भवति। प्रश्नः भवति लिट् धातोरनभ्यासस् इति सूत्रे अत्र धातोः इति ग्रहणस्य का आवश्यकता वर्तते? यतोहि लिट् विधानं धातोरेव भवति, न तु प्रातिपदिकात्। तो लिटि परे अनभ्यासस्य धातोः द्वे भवतः इति सूत्रे तत्र धातोः ग्रहणस्य आवश्यकता नास्ति।
यतोहि लिड् विधानं धातोरेव भवति। फलतः कथमत्र धातुग्रहणम् इति प्रश्नः भवति। उच्यते सश्रीवांसो विसृण्विरे। तो ससुवांसो विसृण्वरे अत्र सश्रीवांसो विसृण्वरे अत्र किमस्ति? अत्र एतस्मिन् सूत्रे अत्र यः प्रश्नः समुत्थापितः तस्य तात्पर्यं किमस्ति? तत्र एवमस्ति श्रुश्रवणे धातोः यदात्र लिट् लकारः भवति लिटः स्थाने अत्र झ प्रत्ययः भवति तस्य स्थाने लिटस्तझयोरेस् इरेच् इति सूत्रेण अत्र इरेच् इति आदेशः भवति। वि श्री इरे इति जायते। अत्र क्रिया लिट् परस्य अनुप्रयोगः ततश्च अत्र किं भवति? अत्र विसृण्विरे इत्यत्र किमस्ति? यत एवमेव इम इंद्राय सुन्विरे अत्र एषु स्थलेषु अत्र श्रुधातोः श्रुवा श्री च इति नेन श्रीभावः श्नु प्रत्ययः भवति। पुष्टवे सार्धातुके इत्यनेन यणादेशः भवति। एवं सुन्निरे इत्यत्रापि श्नु धातुः तथापि अत्र धातुग्रहणात् इह विकरणस्य द्विर् न भवति। अत्रापि एवमेव अस्ति शृण्विरे इत्यत्र सुनिविरे इत्यत्र धातुग्रहणात् सामर्थ्यात् अत्र विकरणस्य द्विर्वचनं न भवति। यस्तत्र धातु तस्य विकरणेन व्यवहितात् न भवति एव रूपेण अत्र प्रतिपादितम्। एवं एतस्य विचारस्य स्वरूपं वर्तते। प्रश्नः भवति अत्र अनभ्यासस्य इति कथनस्य का आवश्यकता वर्तते? तो कृष्णो नाना नो नाव वृषभो यदीयम् अत्र तोर्नूयते इति नो नाव सामान्य मरुतः समिमिक्षु लिटि इत्यस्य उसन्त इति प्रयोगः एवं रूपेण अत्र कथितः वर्तते। तो इत्थम् अग्रे तावत् व्याचक्षाणः नागे तत्र काशिकाकारः कथयति द्विवचन प्रसंगे छन्दसि वा इति वक्तव्यम्। छन्दसि विषये यत्र द्वित्वकार्यं भवति तत्र नित्यं द्वित्वकार्यं न भवति, अपितु वैकल्पिकं द्वित्वं कार्यं भवति। तद् यथा यो जागार तमृतः कामयन्ते, यो जागार यो एवं अत्र तो यो जागार तम ऋचः कामयन्ते वाति प्रियाणि एषु स्थलेषु अत्र छन्दसि विषये द्वित्वस्य अदर्शनात् ज्ञायते दुर्वचन प्रसंगे छन्दसि इत्यत्र वा कथनम् उचितमेव। तो एवं अत्र एतत् सूत्रस्य व्याख्यानम् अत्र काशिकादृशा अत्र कृतमस्ति। भाष्यकारः लीड् धातोरनभ्यासस्य इति विषये कीदृशं विचारं प्रस्तौति तावत् विचार्यते। भाष्यकारः अपि धातोः ग्रहण विषये पूर्वं प्रश्नम् उत्थापयति। सः कथयति धातोरिति किमर्थम्?
उच्यते यहाँ चक्रे इति प्रयोगः वर्तते एतस्य। यतो हि अत्र इह धातोः यदा द्वित्वादिकार्ये सति क्षमता अत्र इह धातोः यदा आम इत्यस्य अनुप्रयोगः भवति, आम प्रत्ययः, तो आम प्रत्ययः यः इहाम इति यः समुदायः, स समुदाय धातुर्नास्ति। धातोरभावात् अत्र द्वित्वादिकार्यो न भवति। धातोः इति अभावे अत्रापि तत्र द्वित्वादिकार्यं स्यात्। अतः धातुग्रहणम् आवश्यकं वर्तते। एतत् सूत्रं ददाति स्वयमेव ग्रन्थकारः, नैतदस्ति। लिट् इत्युच्यते न चात्र लिटं पश्यामः। लिट् अत्र उच्यते, लिट् परे धातुरनभ्यासस्य द्वित्वं भवति। न चात्र लिटं पश्यामः, तो लिटः लुक् जायते। उच्यते प्रत्ययलक्षणेन लिट् प्रत्ययम् आदात्र कार्यं करणीयं वर्तते। तदा उच्यते न भवतु तत्र तदमिति न लुमता तस्मिन् इति प्रत्ययलक्षण प्रतिषेधः। प्रत्ययलक्षण प्रतिषेधः स्यात्, प्रत्ययलक्षण तस्य उपस्थितिरेव न स्यात्। तो इदं तर्हि सश्रीवांशो विसृणवीरे। तो सश्रीवांशो विसृणवरे अत्रापि श्रुवः लिटि री धातो छन्दपि स्युभयथा इति सार्वधातुकत्वम् अनुकूलतः तो एवं अग्रे तावदुच्यते यत् न लुमता तस्मिन् इति प्रत्ययलक्षण प्रतिषेधः। न लुम अत्र प्रत्ययलक्षणेन तत्र लकारम् अत्र लिट् लकारं तत्र न नेतुं शक्यते। इदं तर्हि सश्रीवांशो विसृण्विरे विसृण्विरे इति प्रयोगः। अत्र शुवो लिट् इरे छन्दस्युभयथा इति सार्वधातुकत्वात् श्रुवः श्रीभावः एवं उष्णु प्रत्ययस्य वर्तेन विसृण्विरे इति भवति। अत्र विकरणान्त यः समुदायः स लिट् परः न धातुः तदीय प्रथमः एकाचः अत्र द्वित्वं न स्यात्। एवं अत्र धातोः ग्रहण विषये अत्र उक्तवान्। लिट् द्विवचने जागर्ते वा वचः एवमेव लिट् द्विर्वचने अर्थात् लिट् परे द्वित्व विधाने जागर्ते वेति वक्तव्यम्। जाग्रे धातोः अत्र वैकल्पिकं द्वित्वं कथनीयम्। यो जागार तमृचः कामयन्ते, यो जजागार तमृचः कामयन्ते, एवं रूपेण तत्र करणीयम्। प्रश्नः भवति अनभ्यासस्य इति किं कथितं वर्तते। उच्यते कृष्णो नो नाव प्रसवो यदीयम्। तो अत्र कृष्णो नो नाव वृषभो यदीयम्, अत्र नोनाव इत्यत्र यः धातुः वर्तते नोनूयते इति नोनाव। तो अत्र अनभ्यासस्य इत्यभावे अत्र दोषः स्यात्। अतः अनभ्यासस्य इति कथितं वर्तते। अभ्यास प्रतिषेधानार्थक्यं च छन्दसि वा वचनात् इति अपरं वार्तिकम्। उच्यते अभ्यास प्रतिषेधश्च अनर्थकः। अभ्यासस्य द्वित्वस्य यः प्रतिषेधः तत्र अर्थवान् नास्ति। कृष्णो नो नाव वृषभो यदीयम् नो नियतेर्नोर्नाव इत्येवं रूपेण श्रीवत् अत्र किं कारणं छन्दसि वा वचनात्। छन्दसि अवश्यं छन्दसि वा द्वे भवतः इति वक्तव्यम्। अर्थात् छन्दस् विषये वैकल्पिकं द्वित्वम् एव भवति, नित्यं द्वित्वं न भवति कथनीयं वर्तते। अवश्यं छन्दसि वा द्वे भवतः इति वक्तव्यम्। प्रश्नः भवति किं प्रयोजनं वर्तते तथा कथनस्य। उच्यते प्रयोजनं
आदित्यान्याचिषामहे, तो याचिषामहे इति प्राप्ते देवतानो ददाति प्रियाणि, तो ददाति प्रियाणि दाति प्रियाणि उभयपि सिद्धं भवति। मघवा दातु मघवा ददातु प्रयोगद्वये एकदा द्वित्वं भवति एकदा न भवति। स न स्तुतो वीरवत् धातु स वीरवत् द्रिधातु। तो एवं अग्रे तावत् उच्यते यत एतत् यावत् इदानीं छन्दसि वा द्वे भवतः इत्युच्यते धातु ग्रहणेनापि नार्थः। यदा छन्दसि वा द्वे भवतः इत्युच्यते तर्हि छन्दसि स्वयमेव तत्र धातु ग्रहणं स्यात्, तत्रापि धातु ग्रहणस्यापि आवश्यकता न वर्तते। तो प्रश्नः भवति कस्मान्न एतत्। एवं यह प्रश्न अत्र उत्थापितः यावत् इदानीं छन्दसि वा द्वे भवतः इत्युच्यते धातु ग्रहणेनापि नार्थः, धातु ग्रहणस्यापि अत्र प्रयोजनं नास्ति। कस्मान्न भवति सश्रीवांशो विसृण्वते छन्दसि वा वचनात्, छन्दसि वा वचनात् इत्यत्र न भवति। तदेतत् धातु ग्रहणं सान्यासिकं तिष्ठतु इति समाहितवान् भाष्यकारः। तो धातु ग्रहणं सान्यासिकं तिष्ठतु इत्यस्य किं तात्पर्यम्? उच्यते अत्र धातु ग्रहणाभावे लिट् इत्यादि प्रथम इकाचः एव विशेषणं स्यात्, तथा च पपाच इत्यादौ अत्र। तो एवं रीत्या धातु ग्रहणस्यापि प्रयोजनम् अत्र सम्यक्तया अत्र विहितमस्ति। इत्थमेव अग्रे सूत्रं वर्तते संज्ञयोः। संज्ञो इति सूत्र विषये काशिकाकारः वदति यत् धातुरनभ्यासत्, अत्र लिट् धातुरनभ्यास इति सूत्रात् धातुरनभ्यास इत्यस्य अनुवृत्तिर्भवति। संज्ञो इत्यत्र षष्ठ्यन्तं पदमेतं वर्तते। तेन षष्ठ्यन्तस्य सन्नन्तस्य यगन्तस्य च अनभ्यासस्य धातोः अवयवस्य प्रथमस्य एकाचः द्वितीयस्य वा यथा योगं द्वे भवतः। यथा पिपिक्षति पिपिषत् पीपतिषति, अत्र पच धातोः पिपक्षति इति रूपं भवति सन्प्रत्ययान्तरूपेण। तो एवं अत्र सन्नन्तस्य यगन्तश्चानभ्यास धातोः अवयवस्य प्रथमस्य एकाचः द्वितीयस्य वा यथा योगं एवं अत्र किं भवति यत् सन्नन्तस्य यगन्तस्य च अनभ्यासस्य धातोः अवयवस्य प्रथमस्य एकाच द्वितीयस्य वा यथा योग्यं यथा योगं नाम यथोदाहरणं तदुक्तं भवति। यथा पच धातोः सन् प्रत्ययः तत्र द्वितीये प्रथम एकाचः द्वितीये पिपक्षति इति रूपं भवति। एवं पत धातोः सन् सते पीपतिषति इति भवति। री धातोः सन् प्रत्यये अरिरिषति इति भवति। उन्दी धातोः सन् प्रत्यये कृते सति उन्दिदिशति इति रूपं भवति। यगन्त इत्यत्रापि पापच्यते अटाट्यते या यज्यते अरार्यते एवं पूर्णूनूयते एते अत्र प्रयोगाः एवं भूताः अत्र कथिताः सन्ति, तत्र कार्यं भवति। इत्थं काशिका ग्रन्थे संज्ञो सूत्र विषये अत्र विचारः समायातः। संज्ञो इति सूत्र विषये भाष्येऽपि भूयान् विचारः वर्तते। तत्र आदौ कीदृशः विचारः संज्ञो इति सूत्र विषये भाष्यकारः कथयति संज्ञो अत्र षष्ठी वा वर्तते सप्तमी वा वर्तते। किम इयं षष्ठी आहोषित सप्तमी कीदृशी विभक्ति वर्तते।
अत्र प्रश्नस्य उपरि प्रश्नः कुतः संदेहः भवान् कथम अत्र संदेहं कृतवान् विद्यते तत्र एतदेव कल्पनीयम् यतोहि संज्ञयोः इति यः प्रयोगः सः षष्ठी द्विवचनेऽपि भवति सप्तमी द्विवचनेऽपि भवति तो समान रूपकत्वे संदेहः भवति अयमेव अयमेव तो कियम षष्ठी आहुषि सप्तमी कुतः संदेहः समानो निर्देशः किंचातः समान निर्देश भवतु नाम तेन किमायातम् यदि षष्ठी संज्ञगन्तस्य द्विवचनेन भवितव्यम् यदि अत्र षष्ठी वर्तते तो सन्नन्तस्य यगन्तस्य च द्वे भवतः इति एवं रूपेण तत्र वाक्यं स्यात् यदि षष्ठी संज्ञगन्तस्य द्विवचनेन भवितव्यम् अथ सप्तमी संज्ञयोः परता पूर्वस्य द्विवचनेन भवितव्यम् तदा व्यवहित पूर्वत्व विशिष्टस्य द्वे भवतः इति अर्थः स्यात् प्रश्नः भवति यत्र विशेषः का भवतु नाम संज्ञगन्तस्य द्विवचनेन भवितव्यं तद्भवतु सप्तमी चेत् तत्र संज्ञयोः परता द्विवचनं भवतु नाम कयापि रीत्या द्विवचनं स्यात् उच्यते संज्ञयोः परता इति चेत् दिटोः द्विर्वचनं परादित्वात् संज्ञयोः परता इति चेत् इटः द्विर्वचनं कर्तव्यम् इटः द्विर्वचनं स्यात् अटिटिषति अशिशिषति इति एव रूपेण स्यात् प्रश्नः भवति किं पुनः कारणं न तत्र सिद्ध्यति किं कारणं तत्र एव यथा अत्र सिद्ध्यति तथा तत्र न स्यात् सिद्धिः न भवितुमर्हति एतद् विषये अत्र एवं अत्र संज्ञयोः परतः इति चेत् इटोः द्विर्वचनं कर्तव्यं भवति संज्ञयोः परतः अर्थात् सप्तमी स्वीक्रियते तदा अत्र संज्ञयोः परतः इति चेत् इटः द्विवचनं कर्तव्यं भवति अटिटिषति अशिशिषति एव रूपेण भवति प्रश्नः भवति कथं न भवति तत्र तो एवं अटिटिषति अशिशिषति अत्र यत् द्विवचनम् इटः द्विवचनं भवति किं पुनः कारणेन सिद्ध्यति परादित्वात् परादित्वात् तत्र भवितुमर्हति एवं हन्तेश्चेटः द्विर्वचनं कर्तव्यं भवति जेघ्नीयते अत्र एवं एतस्य विषये चिन्तनं वर्तते अग्रेपि अत्र विचारः अस्ति तद्विषये वयं श्वः तत्र चिन्तनं कर्ता स्मः अद्य अत्रैव तत्र विरमामः सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।